दशमस्कन्धः अथ द्विसप्ततितमोऽध्यायः 72nd chapter रागं भाग्यश्री श्रीशुक उवाच एकदा तु सभा मध्ये अस्थितो मुनिभिर्वृतः ब्राह्मणैः क्षत्रियैः वैश्यैः भ्रातृभिश्च युधिष्ठिरः आचार्य कुलवृद्धैश्च ज्ञातिसम्बन्धि बान्धवैः शृण्वतामेव चैतेषामाभाष्येदम् उवाचः युधिष्ठिर उवाच क्रतुराजेन गोविन्दराजसूयेन पावनीगे यक्ष्ये विभूतिर्भवतः तत्सम्पादयन प्रभो त्वत्पादुके अविरतं वर्ये चरन्ति यायन्ति अभद्रणशने श्रयो गृह्णन्ति विन्दन्ति ते कमलनाभ भवापवर्गम् आशासते यदित आशिष ईशनान्ये तद्देव देव भवतः चरणारविन्दसेवानुभावमिह पश्यतु लोक एषः ये त्वां भजन्ति न भजन्ति तवो भयेषा निष्ठां प्रदर्शय विभो कुरु सृञ्जयान न ब्रह्मणस्त्वपरभेदमतिस्तव स्यात् सर्वात्मनः समदृशः स्वसुखानुभूतेः संसेवतां सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न विपद्ययोऽत्र श्रीभगवानुवाच सम्यग् व्यवसितं राजन् भवता शत्रुकर्षण कल्याणीयेन ते कीर्तिः लोकाननुभविष्यति ऋषीणां पितृदेवानां सुहृदाम् अपि नः प्रभो सर्वेषामपि भूतानामीप्सितः क्रतुराडयम् विजित्य नृपतीं सर्वान् कृत्वा च जगतीं वशे संवृत्य सर्वसंभाराणाकरस्व महाक्रतुम् एते ते भ्रातरो राजन् लोकपालांश सम्भवाः जितोऽस्मि आत्मवता तेऽहं दुर्जयो यो कृतात्मभिः स कश्चिन्न कश्चिन्मत्परं लोके तेजसा यशसा श्रिया विभूतिर्भिर्वापि भवेत् देवोऽपि किमुपार्थिवः श्रीशुक उवाच निशम्य भगवद्गीतं प्रीतः पुल्लमुखाम्बुजः भ्रातॄन् दिग्विजये युङ्क्त विष्णुतेजोपबृंहिता सगदेवं दक्षिणस्यामादिशत्सख सञ्जयैः दिशि प्रतीक्ष्यां नकुलं मुदीक्ष्यां सव्यसाचिनं प्राच्यां विकोदरं मत्स्यैः केकयैः सह मद्रकैः ते विजित्य नृपान् वीरा जगृद्दिग्भ्य ओजसा अजातशत्रवे भूरि द्रविणं नृप यक्ष्यते श्रुत्वाजितं जरासन्दं नृपते ध्यायतो हरिः आहोपायन्तमेवाद्य उद्धवोऽयमुवाचः भीमसेनोऽर्जुनः कृष्णो ब्रह्मलिङ्गधराश्रयः जग्मुर्गिरिव्रजं तात बृहद्रथसुतो यतः ते गत्वा आतिथ्यवेलायां गृहेषु गृहमेदिनं ब्रह्मण्यं समयाचेरन् राजन्या ब्रह्मलिङ्गिनः राजन् विद्या अतिथीन् प्राप्तानर्थिनो दूरमागतान् तन्नः प्रयच्छ भद्रं ते यद्वयं कामयामहे किं दुर्मर्षं तितिक्षूणां किमकार्यम् असाधुभिः किं न देयं मदान्यानां कप्पर समदर्शिनां यो नित्येन शरीरेण सताङ्गेयं यशो ध्रुवम् न अचिनोति स्वयं कल्पः स वाच्य शोच्य एव सः हरिश्चन्द्रोरन्तिदेव उञ्च वृत्तिः शिदर्बलिः यादक्कपोतो भगवो यद्ध्रुवेन ध्रुवं गताः श्रीशुक उवाच स्वरैराकृतिभिर्तां तु प्रकोष्ठैः ज्याहतैरपि राजन्यबन्धून् विज्ञाय दृष्टपूर्वा न चिन्तयत् राजन्यबन्धवो ह्येते ब्रह्मलिङ्गानि बिभ्रते ददामि वीक्षितं तेभ्य आत्मानम् अपि दुस्त्यजम् बलेर्श्रूयते कीर्तिः वितता दुष्पकल्मषा ऐश्वर्याद्रंशितस्यापि प्रव्याजेन विष्णुना श्रियं जिगीर्षतेन्द्रस्य विष्टवे द्विजरूपिणे जानन्नपि महीं प्रादात् वार्यमानोऽपि दैत्यराट् जीवता ब्राह्मणार्थाय कोन्वर्तक्षत्रबन्धुना देहेन पतमानेन नेहता विपुलं यशः इत्युदारमतिप्राह कृष्णार्जुनवृकोदरान् हे विप्राव्रियतां कामः ददामि अप्पशिरोऽपि वः श्रीभगवानुवाच युद्धं नो देहि राजेन्द्र द्वन्द्वशो यदि मन्यसे युद्धार्थिनो वयं प्राप्ता राजन्यानान्नकाङ्क्षिणः असो वृकोदरः पार्थः तस्य भ्रातार्जुनो ह्ययम् अनयोर्मातुलेयं मां कृष्णं जानीहि ते रिपुम् एवमावेदितो राजा जहासोच्चैः स्वगा मागधः आगचामर्षितो मुन्मन्दा युद्धं तर्हि ददामि वः न त्वया भीरुना योत्स्ये युधि विक्लवचेतसा
मथुरां सुपरीं त्यक्त्वा समुद्रं शरणं गतः अयं तु वयसा तुल्यः नातिसक्तो न मे समः अर्जुनो न भवेत् योद्धा भीमः तुल्यबलो मम इत्युक्त्वा भीमसेनाय प्रादाय महतीं गदा द्वितीयां स्वयमादाय निर्जगाम पुरात् बहिः ततः समे कले वीरौ संयुक्ता इतरेतरो जग्धतुर्वज्रकल्पाभ्यां गदाभ्यां रणदुर्मदो मण्डलानि विचित्राणि सव्यं दक्षिणमेव च शरतो शुशुभे युद्धं नटयोरिव रङ्गिनोः ततश्च तच्छता शब्दो वज्रनिष्पेष सन्निभः गदयो क्षिप्तयो राजन् दन्तयोरिव दन्तिनोः ते वै गदे भुजजवेन निपात्यमाने अन्योन्यतोऽंस कटिपादकरोरुजन्त्रोन् चूर्णी बभूवतुरुपेत्य यथार्कशाखे संयुध्यतो द्विहृदयोरिव दीप्तमन्वोः इत्थं तयोः प्रगतयोर्गदयोर्नृवीरौ क्रुद्धो स्वमुष्टिभिरय स्पर्शैरपि निष्टाम् शब्दस्तयो प्रहरतोरिभयोरिवासी निर्घातवज्रपरुषस्थल ताडनोत्तः तयोरेवं प्रगरतोः समशिक्षाबलौजसोः निर्विशेषमभूत्युद्धम् अक्षीणजवयोर्नृप एवं तयोर्महाराजा युध्यतो 27 दिनानि निरगन् तत्र सुहृत्वन् निशितिष्ठतोः एकदा मातुलेयं वै प्राहराजन् नृकोदरः शक्तोऽहं च रासन्दं निर्जेतुं युधि माधव शत्रो जन्ममृति विद्वान् जीवितं च जराकृतम् पार्थमप्यायन् स्वेन तेजसा चिन्तयद्धरिगे सञ्चिन्त्यारिवधोपायम् भीमस्यामोघदर्शनः दर्शयामास विटपम् पाटयन्निव संख्यया तद्विज्ञाय महासत्त्वो भीमप्रहरतां वरः गृहीत्वा पादयो शस्त्रं पादयामास भूतले एकं पादं पदाक्रम्य दोर्भ्यामन्यं प्रगृह्य सखः उदतः पाटयामास शाकामिव महागजः एकपादोर्वृषण कटिपृष्ठस्तनान् सखे एकबाह्वक्षिभू भ्रूकर्णे शकले ददृशः प्रजाः आहाकारो महानासीत् निगते मगधेश्वरे पूजयामास दुर्भीमं परिरभ्य जयाच्युत सगदेवं दत्तनयन् भगवान् भूतभावनः अभ्यसिञ्चद मे यात्वा मगधानामदिं प्रभुः मोचयामास राजन्यान् समृद्धान् मागधेन ये इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे जरासन्दवधो नाम सप्ततितमोऽध्यायः श्री हरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द